शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुष्कामादसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयं वृषभिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तदष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसंयम्य पठे नरः न च विज्ञापयं तस्य सर्वसिद्धिकरं प्रभु विद्यादिलभते विद्या धनादिलभते धनं पुत्रादिलभते पुत्रान् मोक्षादिलभते गतिं जपे गणपतिस्तोत्रं षड्भिर्मासे फलं प्रभे संवत्सरेण सिद्धिं च लभते नाथ संशयः अष्टभ्यो ब्राह्मणे तस्य लिखित्वाय समर्पये तस्य विज्ञापने सर्वा गणेशस्य प्रसादतः कृष्णे नारदपुराणे संकटनाशन गणेशसूत्रं सम्पूर्णम्।